ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று பங்குனி உத்திரம் ராம சீத்தை கல்யாணம் நிகழ்ந்த இந்த தினத்தில் சீதாராம கல்யாண சர்க்கம் படிப்பது விசேஷ பலன் தரும் இல்லத்தில் மங்களங்கள் நிகழ வழிவகுக்கும் திருமணத்திற்கு காத்திருப்போர் இதை தொடர்ந்து படித்து வர திருமண பாகியம் விரைவில் கைகூடி வரும் குடும்பத்தில் சுபிக்ஷமும் ஒற்றுமையும் மகிழ்ச்சியும் அதிகரிக்கும் நாம ஸ்தோத்ரத்தை பார்க்கலாம் ஸ்ரீ சீதாராம கல்யாண சர்க்கம் பாலகாண்டம் எழுபத்தி மூணாம் சர்க்கம் यस्मिन्स्तु दिवसे राजा चक्रे गोदानमुत्तमम् तस्मिंस्तु दिवसे वीरो युधाजित् समुपेयिवान् पुत्रः केकयराजस्य साक्षात् भरतमातुलः दृष्ट्वा पृष्ट्वा च कुशलं राजानमिदमब्रवीत् केकयाधिपति राजा, के राजा स्नेहात् कुशलमब्रवीत् येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयम् स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलामुपयातांस्तु त्वया सह महीपते त्वरयाभ्युपयातोऽहं द्रष्टुकाम स्वसुसुतम् राजा दशरथ प्रियातिथिमुपस्थितं दृष्ट्वा परमसत्कारैः पूजनार्हमपूजयत् ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः प्रभाते पुनरुत्थाय कृ कर्माणि कर्मवित् वित् ऋषिंस्तदा पुरस्कृत्य यज्ञवाटमुपागमत युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिस्सहितो रामः कृतकौतुकमङ्गलः वसिष्ठम् पुरतः कृत्वा महर्षि पितुः समीपमाश्रित्य तस्तौ भ्रातृभिरावृतः वसिष्ठो भगवानीत्य वैदेहमिदमब्रवीत् राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठ दातारमभिकाङ्क्षते दातृप्रतिग्रहीतृभ्याम् सर्वार्ताः प्रभवन्ति हि स्वधर्मम् प्रतिपद्य स्वत्वा वैवाक्यमुत्तमम् इत्युक्तः परमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेज वाक्यं परमधर्मवित् कस्तितः प्रतिहारो मे कस्याज्ञासम् प्रतीक्ष्यते स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव कृतकौतुकसर्वस्व वेदिमूलमुपागताः मम कन्यामुनिःश्रेष्ठ दीता वह्नेरिवार्चिषः सद्योगम् त्वत्प्रतीक्षोऽस्मि वेद्यामस्याम् प्रतिष्ठितः अविघ्नम् कुरुताम् राजा किमर्थमवलम्बते तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि ततो राजा विदेहानां वसिष्ठमिदमब्रवीत् कारयस्व ऋषि सह ऋषिभिःसखधार्मिक रामस्य लोकरामस्य क्रियां वैवाकिकीं प्रभो ततेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकम् प्रपामद्ये तु विधिवद्वेदीं कृत्वा महातपाः अलञ्चकारतां वेदीं गन्धपुष्पैः समन्ततः सुवर्णपालिकाभिश्च छिद्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यै शरावैश्च धूपपात्रैः सदूपकैः शङ्खपात्रैः श्रुवैः

लाजपूर्णैश्च पात्रिभिरक्षतैरभिसंस्कृतैः दर्भैः समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमादाय वेद्या तु जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः ततः सीतां समानीय सर्वाभरणभूषिताम् समक्षमग्ने संस्थाप्य राघवाभिमुखे तदा अब्रवीजनको राजा कौसल्यानन्दवर्दनम् इयं सीता मम सुता सह धर्मचरि तव प्रतीचैनाम् भद्रन्ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा चायेवाणुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साद्विति देवानाम् ऋषीणां वदतां तदा देवदुन्दुविनिर्गोषः पुष्पवर्षो महानभूत् एवं दत्त्वा तदा सीताम् मन्त्रोदकपुरस्कृताम् अब्रवीजनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणागच्छ भद्रन्ते ऊर्मिलामुद्यतां मया मुद्यतामया च पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेवमुक्त्वा जनको भरतम् चाभ्यभाषत गृहाण पाणिम् माण्डव्या पाणिना रघुनन्दन शत्रुघ्नम् चापि धर्मात्मा अब्रवी जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिम् गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुस्ता मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणिन्पाणिभिरस्पृशन् चत्वारस्ते चतसृणा वसिष्ठस्य मते स्थिताः अग्निम् प्रदक्षिणीकृत्य वेदिं राजानमेव च ऋषिंश्चैव महात्मानः सभार्या रघुसत्तमाह यथोक्तेन तथा चक्रुर्विवाहम् विधिपूर्वकम् काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासीदन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिनिर्घोषैर्गीतवादित्र निस्वनैः न ऋतुश्चाप्सरः सङ्गा गन्धर्वाश्च जगुकलं विवाहे रघुमुख्यानां तदद्भुतमदृश्यत ईदृशे वर्तमाने तु तू। तूर्यो दुष्टनिनादिते त्रिरग्निं ते परिक्रम्य वो कुर्भार्या महौजसः अथोपकार्यां जग्मुस्ते स भार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् स शिसङ्गसबान्धवः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे त्रिसप्तितमः सर्गः श्रीसीतारामकल्याणसर्गः सम्पूर्णम् श्रीगुरुभ्यो नमः हरिः